उपक्रमे यन्नत्वा कृतिकृत्यास्यो तन्नमामि गजाननं नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्यावृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां शिवापहाभ्याम् अशेषकल्याणविशेषदाभ्याम् असम्भवाभ्यां चिदसम्भवाभ्याम् अनीश्वराभ्यां जगदीश्वराभ्यां नमः शिवाय साम्बाय सगनाय ससूनवे प्रधानपुरुषेशाय सर्गस्थित्यन्तहेतवे हेतवे सर्वसिद्धीनां कल्मषक्षयहेतवे भवाब्धिसेतवे तुभ्यं नमोऽस्तुर्षकेतवे नमस्तिङ्गजरच्चुम्बी त्वामग्निवर्णां तपसा ज्वलन्तीं वैरोजनी पालु वैरोजनीं कर्मफले शुतिष्ठां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसे तरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्तिभिरत दुर्गा निविश्वा पूश्च पृथ्वी बहुला न वृद्धि भवातोकायतनय यसन्यो विश्वानि न दुर्गः जातवेदस्तुं दन्दनावाचरितादिवर्षि अग्ने अत्रिमन्मनसा गृणानो अस्माकं भोज्यविता तनूनां प्रतनाजितगुं सहमान भुग्नमग्निगुं हिवेम परम सदस्तासु सनः पर्षसुर्गा निविश्वाक्षामद्देवो अतिथिरिताच्चिग्निः प्रत्नाशिखमेभ्यो अध्वरेषु सनात्यहोता नव्यत्सदत्सि स्वाञ्चाग्ने तनवं विप्रयस्वास्मभ्यञ्च सौभगमाजयत्व गोभिर्जुष्टमयजोनिषक्तं च वेन्द्रविष्णो रणो सञ्चरेम नागस्य विष्णुमपि संवसानो वैष्णवीं लोकैहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ओम शांति शांति शांतिः ओम देवी एकाग्र आसीत् सैव जगदण्डमसृजत कामकलेति विज्ञायते शृङ्गारकलेति विज्ञायते तस्याम् अद्यर्नपादवृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विलक्षणम् अविरासं जहादन तस्य भान्तिरत्मजो यत्त्वकेतवः निस्सेवा विश्वा भवनानि सर्वा अवित्यगर्वसुरः अनादेवस्तुभते दधा श्रीमतीदेवी नमो नमः आनन्दकर्पूरविमङ्गल